सौम्येनस्तनयोर्युग्मम् मध्यम् च इन्द्रेण चाभवत् वारुणेन च जङ्घोरो नितम्बस्तेजसा भुवः ब्रह्मणस्तेजसापादौ तदङ्गुल्योर्कतेजस वसूनाञ्चकराङ्गुल्यः कौबेरेण च नासिका तस्यास्तु दन्ताः सम्भोताः प्राजापत्येन तेजस नयनत्रितयञ्जज्ञे तथा पावकतेजस भ्रुवौ च सन्ध्ययोस्तेजः श्रवणावनिलस्य च अन्येषाम् चैव देवानाम् सम्भवस्तेजसाम् शिवाम् ततः समस्तदेवानाम् तेजोराशिसमुद्भवाम् ताम् विलोक्यमुदम् प्रापुरमरामहिषार्दिताः ततो देवादधुस्तस्यै स्वानिः स्वान्यायुधानि च शूलम् शूलाद्विनिष्कृह्य ददौ चक्रम् च दत्तवान् कृष्णः समुत्पाट्य स्वचक्रतः शङ्खम् च वर्णः शक्तिम् ददौ तस्यैहुताशनः मारुतो दत्तवांश्चापम् बाणपूर्णे तथेषुधी वज्रमिन्द्रः समुत्पाट्य कुलिषादमराधिपः ददौ तस्यै सहस्राक्षो घण्टामैरावताद्